नमस्ते ललिता देवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टते मातः अभिरामी नमोऽस्तु ते चन्द्रोदयं कृतवती ताटङ्के नमहेश्वरि आयुर्देहि जगन्मातः अभिरामी नमोऽस्तु ते सुधाघटे स श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामि नमोस्तु ते कल्याणि मङ्गलं देहि जगन्मङ्गलकारिणि ऐश्वर्यं देहि मे नित्यम् अभिरामि नमोस्तु ते चन्द्रमण्डलमध्यस्ते श्रीचक्रराजनिलये अभिरामि नमोऽस्तु ते राजीवलोचने पूर्णे पूर्णचन्द्रविधायिनि सौभाग्यं देहि मे नित्यम् अभिरामि नमोऽस्तु ते गणेशस्कन्दजननि वेदरूपे धनेश्वरि विद्यां च देहि मे कीर्तिम् अभिरामी नमोस्तु ते सुवासिनि प्रिये मातः सौमाङ्गल्यविवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते मार्कण्डेयमहाभक्ता सुब्रह्मण्यसुपूजिते श्रीराजराजेश्वरी त्वम् अभिरामी नमोस्तु ते सान्निध्यं कुरु कल्याणी मम पूजा गृहे शुभे बिम्बे दीपे तथा पुष्पे कुङ्कुमे मम अभिराम्य इदं स्तोत्रं ह्यः पठेच्छक्तिसन्निधौ आयुर्बलं यशो मङ्गलं च भवेत् सुखम् इति श्री अभिरामि श्री अभिरामिस्तोत्रम्